संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतमस्ति। अहमस्मि डॉक्टर सुमन कुमार झा। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य साहित्य विभागे सहायकाचार्यपदे कार्यरतोऽस्मि। अद्य संस्कृत ईपीजी पाठशालायां संस्कृत काव्यशास्त्रान्तर्गतं काव्यदोषम् अधिकृत्य व्याख्यानं करोमि। तत्रापि पाठेऽस्मिन् दोषस्य ये विभागाः सन्ति, यथा पददोषाः, पदांशदोषाः, वाक्यदोषाः, अर्थदोषाः, रसदोषाश्चेति, तेषां सर्वेषां दोषभेदानाम् अत्र विवेचनं क्रियते। यद्यपि दोषतत्त्वस्य प्रथमे व्याख्याने पदांशदोषानां पददोषानां च वर्णनं मया कृतम्, इदानीम् अस्मिन् पाठे वाक्यमात्रदोषाः, अर्थदोषाः, रसदोषाः एतेषां त्रिविधानां दोषानां भेदाः, तेषां भेदानां लक्षणम्, उदाहरणं च, अपि च तेनैव सह रसदोष परिहारोपायाः अपि अत्र निरूप्यन्ते इति। इदानीं प्रस्तावना। साहित्यशास्त्रस्य विवेच्य विषयेषु दोषप्रकरणम् अपि महत्त्वपूर्णम् अस्ति। यतः काव्यम् उत्तमं भवेत्, एतदर्थं निर्दोषत्वम् आवश्यकम्। भरतात् आरभ्य सर्वे काव्यशास्त्राचार्याः काव्येभ्यः निर्दोषता नितराम् आवश्यकी इति निरूपितवन्तः। काव्यं यदि दोषयुक्तं भवति तदा तत् काव्यम् उत्तमं काव्यं न स्वीक्रियते। अतएव तत्र निर्दोषता आवश्यकी अस्ति। भरतादारभ्य पंडितराज जगन्नाथ पर्यन्तं, ततः आधुनिक काव्यशास्त्र पर्यन्तं ये आचार्याः साहित्यशास्त्राचार्याः अभवन्, ते सर्वे आचार्याः स्वसाहित्यशास्त्रग्रन्थेषु दोषतत्त्वस्य विस्तरेण प्रतिपादनं कृतवन्तः सन्ति। तत्र दोषस्वरूपमपि निरूपितम् आचार्यैः, तेनैव सह दोषभेदाः अपि वर्णिताः सन्ति। तत्र काव्यस्यापकर्षकाः दोषाः इति नयेन काव्येषु दोषतत्त्वस्य निवारणम् अनिवार्यम् अस्ति। तत्र यदि दोषाः सन्ति चेत् काव्यस्य काव्यत्वम् अपगच्छति। अतएव तत्र दोषानां निवारणं भवेत् इति आचार्याणाम् अभिमतं। तत्रापि पाठेऽस्मिन् वाक्यमात्र ये दोषाः आचार्यैः निरूपिताः सन्ति, ते वाक्यमात्रदोषाः, पुनः ये अर्थदोषाः निरूपिताः सन्ति आचार्यैः, ते अर्थदोषाः, अपि च ये 14 प्रकारकाः रसदोषाः निरूपिताः सन्ति, ते रसदोषाः अपि अत्र निरूप्यन्ते। तेनैव सह रसदोषपरिहारोपायाः कथं प्रतिपादिताः सन्ति आचार्यैः, तदपि अत्र निरूप्यन्ते इति। इदानीं दोषविभागः। ध्वनिवादिनः आचार्याः प्रायशः पञ्चविधानकाव्यदोषान् निरूपितवन्तः, यथा पददोषाः, पदांशदोषाः, वाक्यदोषाः, अर्थदोषाः, रसदोषाश्चेति। मम्मटात् पूर्वं दोषानां वर्गीकरणं सर्वप्रथमं वामनेन कृतम्। आचार्य वामनेन स्वग्रन्थे काव्यालङ्कारसूत्रवृत्तौ दोषाः चतुर्विधाः प्रोक्ताः, यथा पदगाः, पदार्थगाः, वाक्यगाः, वाक्यार्थगाश्च। वामनेन अलङ्कारदोषा अपि व्याख्याताः। मम्मटादिभिराचार्यैः वामनकृतं दोषवर्गीकरणं स्वल्पांशेन स्वीकृतमपि
न पूर्णरूपेणाभिमतं। तत्र पदपदांशदोषाणां विवेचनं दोषतत्त्वस्य प्रथमे पाठे कृतं। पाठेऽस्मिन् विशेषरूपेण वाक्यदोषाः, अर्थदोषाः, रसदोषाश्च निरूप्यन्ते। तत्रापि दोषाणाम् अदोषत्वं कथं भवति, पुनः रसदोषपरिहारोपायाः के सन्ति तदपि अत्र निरूप्यन्ते। इदानीं वाक्यमात्रदोषाः। वस्तुतः वाक्यदोषाः द्विविधाः सन्ति। ये केचन पददोषेषु प्रोक्ताः ते अपि वाक्यदोषाः भवन्ति, परं तेभ्यो भिन्नाः केचन वाक्यमात्रदोषाः सन्ति ये वाक्येषु एव भवन्ति। तत्र वाक्यदोषसंख्या विषये मम्मट विश्वनाथयोर्मध्ये मतैक्यं न दृश्यते। मम्मटेन 21 वाक्यमात्रदोषाः निरूपिताः, ये केवलं वाक्येषु एव भवन्ति, परं विश्वनाथेन साहित्यदर्पणे 23 वाक्यदोषाः प्रोक्ताः। पूर्वं मम्मटेन प्रतिपादिताः वाक्यदोषाः यथा प्रतिकूलवर्णम्, उपहतविसर्गं, लुप्तविसर्गं, विसन्धिः, हतवृत्तं, न्यूनपदम्, अधिकपदं, कथितपदं, पतत्प्रकर्षं, समाप्तपुनरात्तम्, अर्थान्तरैकवाचकम्, अभवनमतयोगम्, अनभिहितवाच्यम्, अपदस्थपदम्, अपदस्थसमासं, संकीर्णं, गर्भितं, प्रसिद्धिहतं, भग्नप्रक्रमम्, अक्रमम्, अमतपरार्थं चेति वाक्यदोषाः सन्ति। एतेषां वाक्यदोषाणां स्वरूपान्यत्र क्रमशो वर्ण्यन्ते। प्रतिकूलवर्णं, प्रकृतरसाभिव्यञ्जक प्रतिकूलवर्णयुतं वाक्यं प्रतिकूलवर्णदोषयुतं भवति। यथा च उक्तं मम्मटेन रसानुगुणत्वं वर्णानां वक्ष्यते तद्विपरीतं प्रतिकूलवर्णं शृङ्गाररसे प्रतिकूलवर्णत्वम् उदाहरति। अकुण्ठोत्कण्ठया पूर्णम् आकण्ठं कलकण्ठिमां कम्बूकण्ठयाः क्षणं कण्ठे कुरु कण्ठार्तिमुद्धर नायिका समागमोत्सुकस्य कश्चिदुक्तिरियम्। अत्र शृङ्गाररसचित्रणे टवर्गः प्रतिकूलः। शृङ्गाररसे कोमलवर्णोच्चारणे कर्तव्ये तद्विपरीत ठकारोच्चारणोत् प्रतिकूलवर्णत्वं वाक्यदोषः इति भावः। एवमेव यदि क्वचित् रौद्ररसे मृदवो वर्णाः प्रयुज्यन्ते तदा ते प्रतिकूलत्वात् दोषत्वेन स्वीक्रियन्ते, यतोहि रौद्ररसे विकटवर्णाः दीर्घसमासाश्च अनुकूलाः भवन्ति। इदानीम् उपहत विसर्गं, लुप्त विसर्गं च उपहत उत्वं प्राप्तो लुप्तो वा विसर्गो यत्र तत् अर्थात् यस्मिन् वाक्ये विसर्गाः बाहुल्येन उत्वं प्राप्यन्ते तद्वाक्यम् उपहत विसर्गदोषयुतं कथ्यते। उपहत विसर्गत्वं लुप्त विसर्गत्वं च चेति दोषद्वयम् एकेनैव वाक्येन विवृणोति। यस्मिन् वाक्ये विसर्गाः बाहुल्येन लुप्यन्ते तद्वाक्यं लुप्त विसर्गदोषयुतं भवति। दोषद्वयमपि एकस्यैव श्लोकस्य अर्धद्वयम् उदाहरति। यथा धीरो विनीतो निपुणो वराकारो नृपो अत्र सः यस्य भृत्या बलोत्सिक्ता भक्ता बुद्धिप्रभाविताः। अत्र पूर्वार्धे धीरो विनीतो इत्यादौ हसी च इति सूत्रेण, नृपो अत्र इत्यत्र अतो रोरि प्लुताद प्लुतो इति सूत्रेण च रोरुत्वप्राप्तिरूपाद विसर्गोपघाताद उपहत विसर्गत्वम्। उत्तरार्धे तु भृत्या बलोत्सिक्ताः इत्यादौ सकारस्य सस्जुखो रुः इति सूत्रेण रुत्वे भो भगो अघो पूर्वस्तु यो अशि इति सूत्रेण यत्वे हलि सर्वेषां सूत्रेण यलोपे च सति विसर्गस्य लोपात् अदर्शनात् लुप्त विसर्गत्व वाक्यदोषः। विसन्धिः, सन्धिवैरूप्येन युतं वाक्यं विसन्धिदोषयुतं भवति। वैरूप्यमिदं त्रिविधं सम्भवति। विश्लेषः, सन्धिकरणीये स्थाने असन्धिः विसन्धिदोषः। अश्लीलत्वं, सन्धिहेतोः अश्लीलत्वप्रतीतिर् अश्लीलत्वदोषः। कष्टत्वं, सन्धिहेतोः श्रुतिकटुदोषोत्पत्तिः कष्टत्वदोषः। अयम् आशयः। विसन्धिः विरूपः सन्धिः सन्निकर्षो यत्र वाक्ये वैरूप्यं च त्रिधा विश्लेषो अश्लीलत्वं कष्टत्वं च। विश्लेषस्तु प्राप्तस्य तत् संहिताकार्यस्याभावः। विश्लेषो पुनर्द्विविधः। सन्धिरेकपदे नित्यो नित्योधातुपसर्गयोः नित्यः समासे द्रष्टव्यः, अन्यत्र तु विभाषया इति वचनाद् ऐच्छिकः आनुशासनिकश्चेति। अन्यत्र इत्यस्य वाक्ये इत्यर्थः। अतएव पाठान्तरं दृश्यते संहितैकपदे नित्या नित्यधातुपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्षते। हतवृत्तं, छन्दसो हननं निन्दास्पदत्वं हतवृत्तदोषः। दोषोऽपि अयं त्रिविधो भवति। छन्दः शास्त्रविधानेन शुद्धस्यापि वृत्तस्य अप्रतिजननं। छन्दसो
रसानुकूलत्वं पादान्ते लघुवर्णस्य गुरुभावस्य भावः न्यूनपदम् अभीप्सितार्थवाचकस्य कश्चित् पदस्य भावो यत्र तथाविधं वाक्यं न्यूनपददोषयुतं भवति। अधिकपदम् अभीप्सितवाचकेषु पदेषु सकलेषु सत्स्वपि अनावश्यकपदप्रयोगे वाक्यम् अधिकपददोषयुतं कथ्यते। कथितपदम् एकस्यैव पदस्य वाक्ये अनावश्यकरूपेण पुनः पुनः प्रयोगः कथितपददोषः। तादृशं वाक्यं कथितपददोषयुतं भवति। पतत्प्रकर्षम् आरम्भाद् अन्तपर्यन्तं चमत्कारस्य अनिर्वहणं चमत्कृतेर उत्तरोत्तरं हीनत्वं पतत्प्रकर्षो दोषः। तथाविधं वाक्यं पतत्प्रकर्षदोषयुतम् उच्यते। समाप्तपुनरात्तं विवक्षितार्थद्योतकवाक्ये पूर्णताङ्गते अपि पुनः किंचित कथने वाक्यं समाप्तपुनरात्तदोषयुतं जायते। समाप्तं जनितविवक्षितान्वयबोधकं सत् तदन्वयी शब्दोपादानेन पुनरुपात्तं पुनरनुसन्धानविषयः इत्यर्थः। अर्थान्तरैकवाचकं वाक्यस्य प्रथमार्धो यदा उत्तरार्धगतं पदम् आकाङ्क्षते उत्तरार्धो वा पूर्वार्धगतपदम् आकाङ्क्षते तदा वाक्यम् अर्धान्तरैकवाचकदोषयुतं संजायते। तत्र अभवनमतम् अभीष्टपरस्परसम्बन्धरहितं वाक्यम् अभवनमतयोगदोषो दोषोपहितम् अभिधीयते। न भवतीत्यभवन अविद्यमानो मतो अभिमतः योगः सम्बन्धो यत्र तद् अभवनमतयोगम् इत्यर्थः। अनभिहितवाच्यम् अवश्यकथनीय पदकथनरहितवाक्यम् अनभिहितवाच्यदोषयुतम् उच्यते। अवश्यवक्तव्यम् अनुक्तं यत्र तत्र अनभिहितवाच्य वाक्यदोषो भवति। अपदस्थपदम् उचितस्थाने पदम् अप्रयुज्य अप्रयोग्य स्थाने प्रयोजनम् अपदस्थवाक्यदोषो विद्यते। तथाविधं वाक्यम् अपदस्थपददोषयुतं भवति। अपदस्थसमासम् उचित स्थाने समासम् अप्रयुज्य अन्य स्थाने समास प्रयोगो अपदस्थपदसमासदोषः। तथाविधं वाक्यम् अपदस्थसमासदोषयुतम् अभिधीयते। संकीर्णम् एकस्य वाक्यस्य पदानाम् अन्यवाक्यस्य पदेषु प्रवेशः संकीर्णदोषः। तथाविधं वाक्यं संकीर्णदोषोपहितम् उच्यते। यथा च उच्यते मम्मटेन संकीर्णं यत्र वाक्यान्तरस्य पदानि वाक्यान्तरम् अनुप्रविशन्ति। गर्भितम् एकस्य वाक्यस्य अन्यस्मिन् वाक्ये प्रवेशो यत्र तद्वाक्यं गर्भितदोषयुतं कथ्यते। गर्भितं यत्र वाक्यस्य मध्ये वाक्यान्तरम् अनुप्रविशति। प्रसिद्धिहतं कविप्रसिद्धिनाम सामान्योल्लङ्घनं तद्विरुद्धकथनं वा प्रसिद्धिहतदोषः। तथाविधं वाक्यं प्रसिद्धिहतं विद्यते। प्रसिद्धिम् अतिक्रान्तम् इति प्रसिद्धाद् अन्यत्र प्रयोगः प्रसिद्धिहतः। भग्नप्रक्रमं विशेषहेतुं विना प्रकरणस्य क्रमस्य वा भंगो भग्नप्रक्रमदोषः। तथाविधं वाक्यं भग्नप्रक्रमदोषोपहितं जायते। अक्रमम् अविद्यमानः क्रमो यत्र पदानां क्रमस्य अभावः वाक्ये पदानि येन क्रमेण उपस्थापनीयानि तस्मिन् क्रमे अविद्यमाने सति अक्रमं दोषो विद्यते। यत् पदानन्तरं यत् पदोपादानम् उचितं ततो अन्यत्र तदुपादानं यत्र तत् अक्रमम् इत्यर्थः। अमत्परार्थं यदि वाक्यात् द्वोऽर्थो प्रतीयेते द्वितीयस्यार्थस्य प्रकृतार्थविरुद्धत्वम् अमत्परार्थदोषः। तादृशं वाक्यम् अमत्परार्थदोषोपहितम् अवधेयम्। अमतः प्रकृतविरुद्धः परार्थो यत्र प्रकृतरसविरुद्धरसव्यञ्जकत्वम् इति यथा। इदानीम् अर्थदोषाः। शब्ददोषनिरूपणानन्तरं त्रयोविंशतिम् अर्थदोषान् निरूपयति मम्मटाचार्यः। काव्येषु वाच्यार्थे सदोषे सति अर्थदोषाः भवन्ति। अर्थदोषसङ्ख्याविषये मम्मट विश्वनाथयोर्मध्ये मतैक्यं विद्यते। मम्मटेन विश्वनाथेन च स्वस्वकाव्यशास्त्रग्रन्थे त्रयोविंशत्यर्थदोषाः निरूपिताः। यथा मम्मटनिरूपिताः अर्थदोषाः। अर्थोऽपुष्टः कष्टो व्याहत पुनरुक्तदुष्क्रमग्राम्याः संदिग्धो निर्हेतुः प्रसिद्धिविद्याविरुद्धश्च अनवीकृतः सनियमानियम विशेषाविशेषपरिवृताः साकांक्षोपदयुक्तः सहचरभिन्नः प्रकाशितविरुद्धः विध्यनुवादायुक्तस्तक्तपुनः सुकृतो अश्लीलः। त्रयोविंशत्यर्थदोषाणां स्वरूपम् अत्र क्रमशः प्रस्तूयते। अपुष्टार्थदोषः मुख्यार्थस्य अनुपकारकस्य अर्थस्य योजनम् अपुष्टो दोषो भवति। तद्विरहश्च द्विधा अप्रयोजकत्वात् प्रयोजकत्वे अपि अन्यलभ्यत्वाच्च। कष्टः यस्मिन् वाक्ये अर्थो दुरूहः कष्टेन बुद्ध्यो भवति सहृदयेभ्यो अपि का कथा सामान्यजनेभ्यः तत्र कष्टो अर्थदोषः सम्भाव्यते। व्याहतः प्रथमं वस्तुनः उत्कर्षं प्रदर्श्य तदनन्तरम्
अपकर्ष प्रतिपादनम अपकर्षम वा प्रदर्श्योत्कर्ष प्रतिपादनम व्याहतो दोषो वर्तते उत्कर्षो वा अपकर्षो वा प्रागस्येव निगद्यते तस्यैव अथ तदन्यश्चेद व्याहतो अर्थः तदा भवेत् एवं च निंदित्वा पुरस्कृत्वा तदन्यथा करणं व्याहतत्वमिति। पुनरुक्त प्रतिपादितस्यार्थस्य प्रकारान्तरेण पुनः प्रतिपादनं पुनरुक्त दोषो अभिधीयते। दुष्क्रमः वस्तूनां वर्णनक्रमे औचित्यस्याभावो दुष्क्रम दोषो वर्तते। दुष्टो अनुचितः क्रमो यत्र तत्र दुष्क्रमो दोषः। ग्राम्यः ग्राम्यजनसदृशवार्तानां कथनं ग्राम्यदोषो जायते। ग्राम्यः ग्रामसम्भवः अविदग्धोक्ति प्रतिपादितो ग्राम्यकथनं। संदिग्धः द्वयोः अर्थयोः प्रतीतौ को अर्थः समुचितः इति संदेहे सति संदिग्धदोषो अभिधीयते। संदिग्धः संदेह विषयः ततः प्रयोजकरूपमानति यावत्। एवं च प्रकरणाद्यभावात् संदिह्यमानो अर्थः संदिग्ध इति फलितं। निर्हेतुः हेतुरहितस्यार्थस्य प्रस्तवने निर्हेतु दोषो अभिजायते। निष्क्रांतो हेतुर्यस्मादित्यर्थः। अनुपात्त हेतुको अर्थो निर्हेतुरिति यावत्। प्रसिद्धि विरुद्धः लोक प्रसिद्धि विरुद्धस्य कवि प्रसिद्धि विरुद्धस्य वा अर्थस्य प्रस्तुतिः प्रसिद्धि विरुद्ध दोषो अभिधीयते। लोक प्रसिद्धि भ्रांतया प्रयुक्तं लोका प्रसिद्धम लोक प्रसिद्धि विरुद्धम इति उच्यते। कवि संप्रदाय प्रसिद्धि भ्रांत्या शोकांकुरोदगमः कवि संप्रदाय प्रसिद्धो वर्णितः इति कवि प्रसिद्धि विरुद्धो अर्थः। विद्या विरुद्धः शास्त्र विरुद्धस्यार्थस्य प्रस्तुतिः विद्या विरुद्धो दोषो भवति। तत्र सर्वाणि शास्त्राणि स्वीकृतानि सन्ति। अनवीकृतः एकस्य पदस्य नवीनतां वा चमत्कृतिं वा पुनः प्रस्तुतीकरणम् अनवीकृत दोषो भवति। भंग्यन्तरेण प्रकारान्तरेण यन्नवत्वं तन्न प्रापितः स नियम परिवृतः। नियम बंधने अनावश्यके अपि नियम सीमा बंधनम स नियम परिवृत्त दोषो गण्यते। अनियम परिवृतः नियम बंधने अनिवार्ये सत्यपि नियम सीमा बंधनाभावो अनियम परिवृत्त दोषो भवति। विशेष परिवृतः विशेषवाचक पद प्रयोगे अनिवार्ये सत्यपि सामान्यवाचक पद प्रयोगो विशेष परिवृत्त दोषः कथ्यते। अविशेष परिवृतः सामान्यवाचक पद प्रयोगे अनिवार्ये सत्यपि विशेषवाचक पद प्रयोगो अविशेष परिवृत्त दोषो गम्यते। साकांक्षः तथाविधस्य पदस्य प्रयोगाभावो येनार्थ विशेषस्य आकांक्षावतिष्ठते स साकांक्ष दोषो वर्तते आकांक्षया सह वर्तत इति। अपदयुक्तः अस्थाने अनुचित स्थाने वा अनावश्यक पद संयोजनम अपदयुक्त दोषो गम्यते। सहचर भिन्नः विशिष्ट पदार्थैः सह तत् प्रकृति विरुद्ध पदार्थानां वर्णनम उत्कृष्ट पदार्थैः सह निकृष्ट पदार्थानां वर्णनम निकृष्ट पदार्थैर्वा सह उत्कृष्ट पदार्थानां वर्णनम सहचर भिन्नो दोषो भवति। सहचरेषु समविव्याहृतेषु सहचरेभ्यः समविव्याहृतेभ्यो वा भिन्नो विजातीयः इत्यर्थः। विजातीयत्वं च उत्कृष्टता अपकृष्टत्वाभ्यां प्रकाशित विरुद्धः। कवेः अभिष्टार्थ विरुद्धस्य प्रतीतिः प्रकाशित विरुद्धो दोषो अस्ति। प्रकाशितो व्यंजितः विरुद्धः विवक्षितार्थस्य प्रतिकूलो अर्थो येन वाक्यार्थेन सह प्रकाशित विरुद्धः। तथा च प्रतिपादित विवक्षितार्थ विरोधी व्यंजकार्थत्वं प्रकाशित विरुद्धत्वं। विध्ययुक्तः विधेयार्थस्य समुचित प्रकारेण न प्रस्तुतिर विध्ययुक्तो दोषो गम्यते। अनुवादयुक्तः उद्देश्य सकथने तदनुकूल प्रतीति प्रतिपादकार्थस्य अप्रस्तुतिर अनुवादयुक्त दोषो भवति। अयुक्तत्वं चात्र विध्यनुगुणत्वम् अनुवादश्च सिद्धस्योपन्यासः कथनमिति बोध्यम्। त्यक्त पुनः स्वीकृतः वाक्यस्य निराकांक्ष रूपेण पूर्णतां गते अपि केनाप्युपायेन तस्यार्थस्य पुनः प्रस्तुतिः त्यक्त पुनः स्वीकृत दोषो विद्यते। पूर्वं त्यक्तो अनन्तरं पुनः स्वीकृतः पुनरुपात्तः इत्यर्थः। क्रियाकारकान्वयेन निराकांक्षतया समाप्तेऽपि वाक्ये पुनः कारकान्तराभिधानं त्यक्त पुनः स्वीकृतत्वम्। अश्लीलः व्रीडा जुगुप्सा अमंगलसूचकानाम् अर्थानां प्रतीतिः अश्लीलदोषे गण्यते। इत्थं त्रयोविंशति अर्थदोषाः निरूपिताः। यद्यपि यत्र एको दोषः प्रदर्शितः तत्र दोषान्तराण्यपि भवन्ति। विश्वनाथेनापि अनया रीत्येव अर्थदोषाः प्रतिपादिताः। इदानीं रसदोषः। मुख्यार्थतिर्दोषः रसश्च मुख्यः अथवा
रसापकर्षकाः दोषा इति नयेन काव्येषु रसदोषाः निरूप्यन्ते। साहित्यशास्त्रे रसदोषाणां सर्वप्रथमं निरूपणम् आनन्दवर्धनेन ध्वन्यालोके विहितम्। अपि च सर्वप्रथमं दोषस्य सम्बन्धो रसेन सह तेन स्थापितः। ध्वन्यालोकमाधृत्य मम्मटस्य काव्यप्रकाशे विश्वनाथस्य साहित्यदर्पणे रसदोषविवेचनं व्यवस्थिततरं सुस्पष्टं तर्कसङ्गतं च विद्यते। मम्मटेन तत्र काव्यप्रकाशे त्रयोदशरसदोषाः निरूपिताः, यथा व्यभिचारिरसस्थायी भावानां शब्दवाच्यता, कष्टकल्पनया व्यक्तिरनुभाव्यभावयोः प्रतिकूलविभावादि ग्रहो दीप्तिः, पुनः पुनः अकाण्डे प्रथनच्छेदो अङ्गस्याप्यति विस्तृतिः, अङ्गिनो अनुसन्धानं प्रकृतीनां विपर्ययः, अनङ्गस्याभिधानं च रसे दोषाः स्युरीदृशाः। परं विश्वनाथेन साहित्यदर्पणे त्रयोदशरसदोषस्थाने चतुर्दशरसदोषाः स्वीकृताः। तत्र मम्मटोक्ताः त्रयोदशरसदोषास्तु सन्ति एव, परं ततो अधिकः चतुर्दशसङ्ख्याको रसदोषो वर्तते। विश्वनाथेन प्रतिपादितः चतुर्दशो रसदोषो अर्थानौचित्यं वर्तते। ध्वन्यालोककारस्तु अनौचित्यं रसदोषाणां रसभङ्गस्य हि एकमात्रकारणम् आह। यथा अनौचित्यादृतेरान्यद् रसभङ्गस्य कारणं प्रसिद्धौचित्यबन्धस्तु रसस्योपनिषत्परा। मम्मटाचार्यः त्रयोदशरसदोषान् प्रदर्श्य ध्वन्यालोककारस्य अर्थ अनौचित्यसम्बन्धिनीम् उक्तिं च प्रस्तूय अनौचित्यमेव रसभङ्गे हेतुत्वेन जगाद। मम्मट विश्वनाथयोर्मतमनुसृत्य रसदोषाणां स्वरूपाणि अत्र निरूप्यन्ते। तत्र सर्वप्रथमं व्यभिचारी रसस्थायी भावानां स्वशब्दवाच्यता। व्यभिचारी शब्देन निर्वेदादि शब्देन वा रसानां रसशब्देन शृङ्गारादि शब्देन वा स्थायी भावानां स्थायी भाव शब्देन रत्यादि शब्देन वा उपादाने त्रयो दोषाः भवन्ति काव्येषु इत्यर्थः। प्रोक्तानां व्यभिचारी भावानां रसानां प्रोक्तानां शृङ्गारहास्य करुणादीनां च स्थायी भावानां प्रोक्तानां रत्यादीनां च शब्दवाच्यता सामान्यतो वा विशेषतो वा स्वशब्देनोपादानं दोषः इति अन्वयः। तत्र व्यभिचारी भावानां स्वशब्दवाच्यता निर्वेदगलानि शङ्कादयो व्यभिचारी भावाः रसाभिव्यक्तौ सहकारी कारणानि भवन्ति, न च ते स्वशब्दवाच्याः प्रयोजनीयाः, अभिव्यङ्ग्या एव ते रसाभिव्यक्तिहेतवो भवन्ति। तेषां स्वशब्दवाच्यत्वं दोषः एव। यथा सब्रीडादयितानने दृष्टिः शिवायास्तु वः पद्येऽस्मिन् ब्रीडादीनां व्यभिचारिणां स्वशब्दकथने दोषः। एवमेव काव्येषु यदि निर्वेदादीनां व्यभिचारी भावानां स्वशब्देन कथनं क्रियते तदा तत्र रसदोषः आपद्यते। रसस्य स्वशब्दवाच्यता। काव्येषु रसो अभिव्यङ्ग्यं भवति। रसादिलक्षणस्तु अर्थः सर्वदा सर्वथा च व्यङ्ग्यः। रसपदस्य शृङ्गारादिपदस्य वा कथनं स्वशब्दवाच्यत्वं दोष एव। रसस्य सामान्यतो रसपदेन वाच्यत्वं दोषमुदाहरति। तामनङ्गजयमङ्गलश्रियं किञ्चिद उच्चभुज मूललोकितां नेत्रयोः कृतवतो अस्य गोचरे कोऽप्यजायत रसो निरन्तरः। अत्र रसस्य सामान्यतः रसवाच्यता दोषः। अत्र रसपदोपात्त तत्तद्रसाक्षिप्त स्वविभावानुभाव व्यभिचारिभिर्व्यञ्जते रसः, किन्तु रसपदवाच्यात् आस्वादापकर्षः इति भावः। एवमेव शृङ्गारादिरसानां स्वशब्देन वाच्यत्वमपि दोषः सम्पद्यते। स्थायी भावानां स्वशब्दवाच्यता। काव्ये रत्यादयः स्थायी भावाः अपि अभिव्यङ्ग्याः भवन्ति, तेषां स्वशब्दवाच्यत्वं दोषः। उदाहरणं यथा सम्प्रहारे प्रहरणैः प्रहाराणां परस्परं ठनतकारैः श्रुतिगतैरुत्साहः तस्य कोऽप्यभूत्। अत्रोत्साहस्य स्थायी भावस्य उत्साह शब्दवाच्यत्वं दोषः। एवमेव अन्येषां स्थायी भावानामपि काव्येषु यदि शब्दशः प्रयोगः कविभिः क्रियते तदा तत्र दोषः जायते। अनुभावानां कष्टकल्पना। रसविशेषस्याभिव्यक्तौ अनुभावो अयं कस्य रसस्येति निश्चयो यदि न भवेत् कष्टेन वा भवेत् तदा तत्र अनुभावानां कष्टकल्पना दोषो अङ्गीक्रियते। विभावानां कष्टकल्पना। रसविशेषस्याभिव्यक्तौ विभावो अयं कस्य रसविशेषस्येति निश्चयो कष्टेन यदि कल्प्यते तदा तत्र विभावानां कष्टकल्पना दोषः। प्रतिकूलविभावादिग्रहणं। प्रकृतरसविपरीतानां विभावादीनां वर्णनमपि दोषः। प्रतिकूलः प्रकृतरसादेर्विरुद्धो
यो रसादिः तद्विभावानुभव व्यभिचारिणां ग्रहो ग्रहणम् उपादानम् इत्यर्थः। उदाहरणं यथा प्रसादे वरतस्व प्रकट्य मुदं संतज्य रुषं प्रिये शुष्यन्त्यङ्गान्यमृतमिव ते सिञ्चतु वचः निधानं सौख्यानां क्षणमभिमुखं स्थापय मुखं न मुग्धे प्रत्येतुं प्रभवति गतः कालहरिणः। अत्र प्रकृते शृङ्गारे प्रतिकूलस्य शान्तरसस्य प्रकाश्यमानकाल अनित्यतारूपः उद्दीपनविभावः एतत् प्रकाशितो निर्वेदरूपः शान्तः स्थाय्याख्यव्यभिचारी च स्फुटमेव गृह्यते इति रसदोषः। अत्र शृङ्गारे प्रतिकूलस्य शान्तस्य अनित्यता प्रकाशनरूपो विभावः तत् प्रकाशितो निर्वेदश्च व्यभिचारी उपात्तः एवमेव अनुभावस्यापि प्रतिकूलत्वं रसदोषः। इदानीं पुनः पुनः दीप्तिः। रसविशेषस्य प्रसङ्गे पूर्णताङ्गते अपि तस्य अनावश्यकरूपेण पुनः पुनरुद्दीपनं दोषः। पुनः पुनर्यथा कुमारसम्भवे रतिविलापः। अत्र एकस्यैव पुनः पुनरास्वादः सहृदयानां वैरस्याय इति दूषकताबीजम्। अकाण्डे प्रथनं रसविशेषस्य अभिव्यञ्जनस्यानवसरे अपि तस्यैव रसस्य संयोजनं दोषः। अकाण्डे अनवसरे रसस्य प्रथनं विस्तारः वर्णनम् इत्यर्थः। अर्थात् अनवसरे यदि रसस्य विस्तारेण वर्णनं क्रियते तदा रसदोषो भवति। उदाहरणं यथा वेणुसंहारे द्वितीये अंके अनेकवीरक्षये प्रवृत्ते भानुमत्याशः दुर्योधनस्य शृङ्गारवर्णनम्। अर्थात् तदानीं करुणवीरादिरेव आस्वाद्यते न तु शृङ्गार इति रसदोषः इति भावः। तदा करुणस्य वीरस्य वा अवसरो न शृङ्गारादेः न हि शोकोत्साह वासनानिरुद्धे प्रतिपत्रिचेतसि शृङ्गारादिः पदमपि लभते सुतराम् आस्वादः इति भावः। अतो अत्र रसदोषः प्रवर्तते। अकाण्डेच्छेदः रसविशेषस्य अभिव्यञ्जनस्यावसरे विद्यमाने अपि तस्य विच्छेदकरणं दोषः एव। अकाण्डे नाम अनवसरे विच्छेदो यथा वीरचरिते द्वितीये अंके राघवभार्गवयोः धाराधिरूढे वीररसे कंकणमोचनाय गच्छामि इति राघवस्योक्तो अनेन तत्र रसदोषः उत्पद्यते। अंगस्यातिविस्तृतिः काव्ये अंगभूतस्य अप्रधानस्य रसस्य अतिविस्तरेण वर्णनं रसदोषः। यतो अनेन प्रधानो रसः तिरोभूतः एव प्रतीयते। अर्थात् काव्येषु नाट्येषु वा एको अंगिरसो भवति अन्ये च अंगभूतरसाः भवन्ति। तत्र अंगिनो रसस्येव अतिविस्तरेण वर्णनं भवेत् न तु अंगरसानां। यदि अंगरसानां प्रधानरूपेण वर्णनं भवति तदा अंगिनः रसस्य महत्त्वं न्यूनं भवति। यत् रसदोषः कथ्यते यथा हयग्रीववधस्य हयग्रीवस्य। हयग्रीववधाख्ये नाटके विष्णुः प्रधानभूतो नायकः तद्वर्णनं परित्यज्य अप्रधानस्य हयग्रीवनामनो दैत्यस्य जलकेलिवन विहाररतोत्संवादैर्नायकापेक्षया विस्तरेण वर्णनं हयग्रीवस्यैव नायकत्वं प्रत्यायति। तथा च तदगत एव रसः प्राधान्येन आस्वाद्येत न तु नायकगतः प्रधानो रसः इति दोषः। अंगिनः अननुसन्धानम् अन्यवर्णनेषु तथा प्रसक्तिर् यथा प्रधानरसनिर्वहणम् उपेक्षितम् इव भवेत् तदंगिनो अनुसन्धानं दोषः। अंगिनः प्रधानस्य नायकस्य नायिकायाः वा अनुसन्धानम् अपरामर्शो विस्मरणम् इत्यर्थः। प्रबन्धो हि नैकरसेन निर्वहति तत्र नानारसोपादानस्य कवि समय सम्मतत्वात् उपादानं च न प्रधानानां परस्पर निराकांक्षत्वात् इति एकस्याङ्गित्वम् अन्येषाम् अंगत्वं रसवैचित्र्यार्थं वाच्यं। तत्र यदि अंगी न उपादीयते तदा वैचित्र्यं न प्रतीयते इति दोषः। यथा रत्नावल्यां चतुर्थे अंके बाभ्रव्यागमने सागरिकायाः विस्मृतिः इति। इदानीं प्रकृतीनां विपर्ययः। प्रकृतयः काव्यकथानकपात्राणि दिव्या अदिव्याः दिव्यादिव्याश्च भवन्ति। तथा च बीडरौद्रशृङ्गारशान्तरसप्रधानाः धीरोदात्त धीरोधत्त धीर्ललित धीरशान्तः उत्तमाधम मध्यमाश्च नायकाः वर्तन्ते। तत्र प्रकृत्योचित्यमनुसृत्य तेषां व्यवहाराः वर्णनीयाः। विपर्यये तु अनौचित्यं भवति स च महान् दोषः। देशकालवयोजात्यादीनां
वेशव्यवहारादिकम् उचितमेव कविभिः उपनिबद्धव्यम्। यत् प्रकृतो यद् वर्णनम् अनुचितं तद् वर्णनं प्रकृतिविपर्ययः। प्रकृतयोः नायकाः अर्थात् पात्राणां प्रकृतिम् अवलम्ब्य एव तेषां व्यवहाराः प्रदर्शनीयाः। तद्विपरीतव्यवहारवर्णनेन अनौचित्यं भवति, स तु काव्ये महान् दोषः। इदानीम् अनङ्गस्याभिधानम्। अनङ्गस्येत्यस्य व्याख्यानं रसान् उपकारकस्येति, अर्थात् वर्णनं यदि प्रकृतरसस्योपकारकं तदुत्कर्षसहायकं च न भवति तद्दोषः एव। वर्णनमनां प्रशंसनं यथा कर्पूरमञ्जर्यां नायिकाया स्वात्मना च कृतं वसन्तवर्णनमनादृत्य बन्दीवर्णितस्य राज्ञा प्रशंसनं। तत्र राज्ञा मण्डपालेन बन्दीवर्णितस्य वसन्तस्य वर्णनं प्रकृतरसस्यानुपकारकम् इति अनुचितम् इत्यर्थः। अनुचित्यरसविच्छेदः हेतुः। एवं काव्येषु रसचित्रणं वर्णनं च सर्वदा सर्वथा च औचित्ययुतं भवेत्। इत्थं त्रयोदशरसदोषाणां निरूपणानन्तरम् अर्थानौचित्यरूपं रसदोषमपि निरूपयति। मुख्यरूपेण अयमेव रसभङ्गस्य कारणं विद्यते। विश्वनाथो अर्थानौचित्यं चतुर्दशदोषं प्रोवाच, सोऽपि अत्र वर्ण्यते। अर्थानौचित्यं देशकालपरम्परादिप्रतिकूलवर्णनम् अर्थानौचित्यदोषो वर्तते। अनेन रसस्य अनौचित्यम् अभिव्यज्यते। इदानीं रसगद्दोषानाम् अनित्यत्वं दोषपरिहारश्च। अत्र ये चतुर्दशविधाः रसदोषाः प्रकृतिताः ते सर्वासु अवस्थासु दोषाः एव न भवन्ति। अनौचित्यं रसभङ्गस्य मुख्यं कारणमिति पूर्वं मे प्रतिपादितम्। यदि विशिष्टासु अवस्थासु रसभङ्गो न जायते तदा रसदोषस्थितिरपि न भवति। निम्नलिखितासु अवस्थासु रसदोषेषु दोषत्वं नैवावतिष्ठते। यथा विभावैरनुभावैश्च कश्चिद् व्यभिचारी भावस्य यदौचित्येन प्रतीतिर्न भवेत्, व्यभिचारिणः स्वशब्दवाच्यत्वे अपि न तत्र रसदोषः। यथा क्वचिद् उक्तो स्वशब्देन न दोषो व्यभिचारिणः अनुभावविभावाभ्यां रचना यत्र नोचिता। द्वितीया अवस्था प्रकृतरसविरुद्धं विभावानुभव व्यभिचारी भावानां बाध्यत्वेन कथनं न दोषः, गुणः एव तत्। यथा संचार्यादिर्विरुद्धस्य बाध्यत्वेन गुणो वचः। तृतीया अवस्था अधोलिखिता अवस्थासु परस्परविरोधिनां रसानाम् अभिव्यञ्जने न दोषः। यथा प्रकृतरसविरोधिनो रसस्य स्मर्यमाणत्वेन वर्णनं, विरोधिनः रसस्य साम्यत्वेन विवक्षा। कश्चिद् अन्यस्य रसस्य अङ्गीभावं प्राप्तस्य विरोधिरसानाम् अङ्गभावेन वर्णनं। यथा स्मर्यमाणो विरुद्धोऽपि साम्येनाथ विवक्षितः अङ्गिन्यङ्गत्वमापन्नो तो न दुष्टौ परस्परम्। अधोलिखितैरुपायैः रसविरोधरूपदोषाणां परिहारो जायते। यथा आश्रयैक्ये विरोधिनो रसाः भिन्नाश्रयत्वेन व्यवस्थापनीयाः। नैरन्तर्येण विरोधिनो रसाः अविरोधिना रसेन व्यवहिताः कर्तव्याः। यथा चोक्तं मम्मटेन आश्रयैक्ये विरुद्धो यः स कार्यो भिन्नसंश्रयः रसान्तरेणान्तरितो नैरन्तर्येण यो रसः। इत्थं मम्मटादिभिराचार्यैः प्रोक्तं काव्यदोषाः न नियताः। न कोऽपि दोषः सर्वासु अवस्थासु दोषत्वेन अवतिष्ठते। कविः स्वप्रतिभासामर्थ्येन दोषानपि गुणत्वेन व्यवस्थापयितुं क्षमते। मम्मटाचार्येण विश्वनाथेन च अनेकेषां दोषाणां तथाविधं रूपं वर्णितं यथा दोषाः अपि गुणाः भवन्ति। विश्वनाथेनोक्तं मनीषिणः औचित्यापेक्षया दोषेषु अदोषत्वं वा गुणत्वं वा दोषगुणत्वं वा आपादयन्ति। यथा अन्येषामपि दोषाणाम् इत्यौचित्यान् मनीषिभिः अदोषता च गुणता ज्ञेया च अनुभयात्मता। इदानीम् अन्येषां दोषाणां परिहारोपायः। एवमेव साहित्यदर्पणकारेण दोषाणां नित्यत्वम् अनित्यत्वं च केषाञ्चित् दोषाणां च दोषाभावत्वमपि प्रतिपादितं। तत्र सर्वेषां दोषाणां निर्दोषत्वम् अदोषत्वं च प्रतिपादितम् अस्ति इति। इदानीं विषयसङ्ग्रहः। इत्थं पाठेऽस्मिन् साहित्यशास्त्रे दोषतत्त्वस्य यत् निरूपणम् आचार्यैः कृतम् अस्ति तत् निरूपणम् अत्र मया प्रतिपादितम्।
तत्र ऐतिहासिक कालक्रमेण साहित्यशास्त्राचार्याणां दोषविषयकं यत् चिन्तनं विद्यते तत् चिन्तनम् अत्र कालक्रमेण मया प्रस्तुतं। तेनैव सह दोषविभागः अर्थात् दोषतत्त्वं काव्येषु महत्तत्त्वं भवति। अतएव सर्वैः शास्त्रकारे काव्यलक्षणेषु दोषतत्त्वस्यापि उल्लेखः कृतः। यथा तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि। अनेन ज्ञायते यत् काव्येषु दोषस्य निवारणं नूनमेव कविभिः करणीयं। तत्र आचार्यैः पंचविधाः दोषाः निरूपिताः सन्ति। यथा पददोषाः, पदांशदोषाः, वाक्यदोषाः, अर्थदोषाः, रसदोषाश्चेति। तत्रापि पददोषाः अपि षोडशविधाः सामान्यतः सन्ति। पुनः तेषु षोडशभेदेषु अपि केचन वाक्यदोषाः अपि भवन्ति, केचन पदांशदोषाः अपि भवन्ति। पुनः ये वाक्यमात्रदोषाः भवन्ति ते एकविंशतिधाः सन्ति। तेषाम् एकविंशतिविधानां वाक्यदोषाणाम् अत्र स्वरूपं मया प्रतिपादितं। स्वरूपेण साकम् एव उदाहरणमपि केषाञ्चित् वाक्यदोषाणाम् अत्र प्रतिपादितं। पुनः अर्थदोषाः तत्र काव्यप्रकाशकारेण त्रयोविंशतिसङ्ख्याकाः अर्थदोषाः निरूपिताः सन्ति। तेषां त्रयोविंशतिसङ्ख्याकानाम् अर्थदोषाणाम् अत्र स्वरूपं मया निरूपितं। स्वरूपेण सह केषाञ्चित् अर्थदोषाणां लक्षणमपि उदाहरणमपि अत्र प्रतिपादितं। पुनः ये रसदोषाः सन्ति, सर्वेषु दोषेषु ये प्रमुखाः भवन्ति रसदोषाः, यतोहि रसस्यापकर्षकाः दोषाः, काव्यस्यापकर्षकाः दोषाः मुख्यार्थतिरदोषः इति। तत्र मम्मटाचार्येण त्रयोदशरसदोषाः निरूपिताः सन्ति। पुनः विश्वनाथाचार्येण स्वग्रन्थे साहित्यदर्पणे 14 संख्याकाः रसदोषाः प्रतिपादिताः। एतेषां 14 संख्यकानां रसदोषाणाम् अत्र स्वरूपं निरूपितं। तेनैव सह तेषां सर्वेषां रसदोषाणाम् उदाहरणानि अपि मया अत्र प्रतिपादितानि। अथ च रसदोषनिरूपणावसरे एव यावन्तः रसदोषाः आचार्यैः प्रतिपादिताः तेषां रसदोषाणां कदाचित् परिहारोपायाः अपि आचार्यैः प्रदर्शिताः सन्ति। अतः अत्र पाठेऽस्मिन् रसदोषपरिहारोपायाः अपि निरूपिताः। अर्थात् कैः उपायैः ते रसदोषाः अदोषाः कर्तुं शक्यन्ते तदपि पाठेऽस्मिन् निरूपितं। पुनः अन्ये ये दोषाः सन्ति तेषामपि दोषाणाम् अदोषत्वं कथं कर्तुं शक्यते तदपि अत्र विचारितं। तत्र आचार्यैः उक्तमस्ति यत् कविप्रतिभावशात् कविस्वसामर्थ्येन यत् दोषाः ये दोषाः तत्र भवन्ति तेषां दोषाणां निवारणमपि तत्र कर्तुं शक्यते। अनेन विवेचनेन काव्यदोषाणां ज्ञानं नितरां भविष्यति इति मे मतिः। धन्यवादः।